पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि वन्दे वृन्दावनचरं वल्लवी जनवल्लभं जयन्ती सम्भवं धाम वैजयन्ती विभूषणम्। नमः सर्वेभ्यः। स्क्रीन् दृश्यते किल? दृश्यते भगिनि। श्रूयते किल? यादवाभ्युदय महाकाव्यस्य प्रथमसर्गे वयं 83तमं श्लोकं 84तमं श्लोकं च गतवर्गे पठितवन्तः। तत्र देवाः भगवन्तं किं निवेदयन्ति इति दृष्टवन्तः। यदि कंसादयः शल्याः यदि निष्कासिताः स्युः तर्हि भूदेवी अनन्तमूर्तेः तव हे भगवन् अनन्तमूर्तेः तव शिखण्डकरूपेण शोभाम् आवहति इति। 83तमः श्लोकः आसीत्। कंसप्रभृतिभिः सेयं शल्यैरिव समुद्धृतैः चिरं भवतु ते पृथ्वी शेषमूर्तेः शिखण्डकः इति। कंसप्रभृतिभिः इति आरभ्य अयं श्लोकः। अस्य अन्वयः सा इयं पृथ्वी शल्यैः इव समुद्धृतैः कंसप्रभृतिभिः चिरं ते शेषमूर्तेः शिखण्डकः भवतु। तन्नाम पृथिवी अत्यन्तं भारयुक्ता जाता अस्ति इदानीम्। एते अधर्मिणः एतेषां नाशः भवति चेत् लाघवं प्राप्य सा पृथ्वी सा इयं पृथ्वी काकपक्षरूपेण शेषमूर्तेः तव भवति भवतु एवं सुमहा भवतु सोढुं सुकरा योग्या भवतु। अग्रिमः श्लोकः प्रबोधसुभगैः स्मेरैः प्रसन्नैः शीतलैश्चनः कटाक्षैः प्लावय क्षिप्रं कृपैकोदन्वधूर्मिभिः। अत्र भगवतः कृपागुणस्य आविष्करणाय गुणः एव अस्मान् तारयति इति देवाः वदन्ति। भगवतः कृपा तु किञ्चन अन्तः विद्यमानः गुणः, किन्तु तस्य बहिर्प्रकटनं कथं भवति? मन्दस्मितः, अनन्तरं कटाक्षवीक्षणम्, एतत् शीतलता तन्नाम तापहरणं। यदा भगवतः कृपा वर्षणं भवति तदा संसारतापः एव ह्रियते भक्तस्य। अतः एव हरः हरिः इति नाम भवति, दिव्यं नाम भवति भगवतः। प्रसन्नता नाम आनुकूल्यं भवति। भगवतः कृपायाः अनुग्रहस्य पात्रं भवति
यः सः भक्तः इति तदेव प्रसन्नता। अतः एव प्रसीद प्रसीद इति प्रार्थयन्ते भक्ताः स्मेरैः स्मितमुखैः विकासैः प्रबोधसुभगैः। तन्नाम दीर्घयोगनिद्रातः यदा भगवतः उत्थानं भवति तदा योगनिद्रायाः अपगमेन कान्तैः स्मेरैः भ्रूविलासादिभिः स्मितमुखेन भक्तजनतापहरैः तरंगैः अस्मान् प्लावय अस्मान् सेचय। यथा समुद्रतरंगाः भौतिकतापं हरन्ति शीतलत्वं प्रयच्छन्ति विकासेन जनान् हर्षयन्ति उपरि उत्थानेन विकासं प्राप्य जनान् चिन्तयामः समुद्रदर्शनं सर्वे इच्छन्ति किन्तु तरंगाः एव न स्युः चेत् तद्द्रष्टुं तावत् तत्र कौतुकं न स्यात् जनानाम्। अतः तरंगाः निश्चयेन तत्र जनान् हर्षयन्ति मोदयन्ति एव। अतः तादृशं तव वीक्षणम् अपि तव कटाक्षवर्षणं यद् भवति तद् अस्मान् प्लावयतु अस्मान् सेचयतु यथा समुद्रतरंगाः कुर्वन्ति तथा इति अत्र द्वितीयेन श्लोकेन कविवरः निवेदयति। अद्यतनश्लोकं पश्यामः। अद्य सरलाः श्लोकाः सन्ति अतः वयं 3 श्लोकान् स्वीकृतवन्तः पठनाय। 85तमात् श्लोकात् पश्यामः यावत् शक्यम् अध्ययनं कुर्मः। अहं वदामि भवन्तः न वदन्तु। कोऽपि एकः अन्म्यूट् कृत्वा वदति चेत् सम्यक्। त्वयि न्यस्तभराणां नः त्वयि नस्तभराणां नः त्वमेतां क्षन्तुमर्हसि त्वमेतां क्षन्तुमर्हसि विदिताशेषवेद्यस्य विदिताशेषवेद्यस्य विज्ञापनविडम्बनाम् विज्ञापनविडम्बनाम् त्वयि न्यस्तभराणां नः त्वमेतां क्षन्तुमर्हसि विदिताशेषवेद्यस्य विज्ञापनविडम्बनाम्। अस्य श्लोकस्य पदच्छेदः त्वयि न्यस्तभराणां नः त्वम् एतां क्षन्तुम् अर्हसि विदिताशेषवेद्यस्य विज्ञापनविडम्बनाम्। यदा वयं सामान्यतया लोके अपि कञ्चन ज्येष्ठं जनं द्रष्टुं गच्छामः अथवा कार्यालये वा गृहे वा तर्हि कदाचित् वयं वदामः भवान् सर्वं जानाति एव तथापि अहं निवेदयामि। अहं स्वयं निवेदयितुम् इच्छामि मम कष्टं किम् अपेक्षितम् इति। तादृशं देवाः आन्तं सर्वं निवेदितवन्तः। कथं क्लेशः जायते कथम् एते कण्टकाः पृथिव्याः भारं वर्धयन्तः पीडयन्ति अधर्मः सर्वत्र विततम् इति सर्वं निवेदयित्वा तस्य सर्वं विनिवेद्य तस्य परिहारः कः
इति अपि ते निवेदयन्ति। ततः परं वदन्ति सर्वज्ञस्य तव सन्निधौ वयम् एवं सर्वं विस्तरेण यद् उक्तवन्तः तत्तु अकृत्यं कर्तुं न योग्यं, तथापि वयम् अस्माकं स्वभाववशात् वयम् एवं कृतवन्तः, तत्त्वं क्षन्तुमर्हसि इत्येव ते वदन्ति देवाः। पदच्छेदः दृष्टः। अन्वयरचनायाम् अर्हसि इति क्रिया, त्वम् इति कर्तृपदं तत्र अवगतमेव। किं कर्तुम् अर्हसि? क्षन्तुं। कां क्षन्तुमर्हसि? विडम्बनां क्षन्तुमर्हसि। विज्ञापनविडम्बनां वयं यद् निवेदयामः किल तत् कथनं विडम्बनामेतां त्वं क्षन्तुमर्हसि। कस्य सविधे विज्ञापनविडम्बनां? तव सविधे, तव समीपे। कीदृशस्य तव? विदिताशेषवेद्यस्य तव। अत्र तव इति पदं नास्ति, विदिताशेषवेद्यस्य। अशेषं वेत्ति भगवान्, सर्वं जानाति, तस्य पुरतः वयम् एवं निवेदयामः इति तत्त्वं क्षन्तुमर्हसि। केषां विज्ञापनविडम्बनां? नः अस्माकं। कीदृशानां नः? वयं कीदृशाः? न्यस्तभराणाम्, आश्रितानां, प्रपन्नानां। कस्मिन् न्यस्तभराणां? त्वयि। अस्माकं रक्षणभारः कुत्र निक्षिप्तः? त्वयि निक्षिप्तः। तादृशे त्वयि आश्रिताः, त्वाम् आश्रिताः वयम् एवं यत् सर्वं निवेदयामः तत्त्वं क्षन्तुमर्हसि। तदकृत्यं कर्तुम् अयोग्यं, किन्तु वयं कृतवन्तः, तत्त्वं क्षन्तुमर्हसि इति अर्थः। अन्वयः त्वयि न्यस्तभराणां नः विदिताशेषवेद्यस्य तव इति अध्याहृतं विज्ञापनविडम्बनामेतां त्वं क्षन्तुमर्हसि। प्रतिपदार्थं पश्यामः। त्वयि भवति, न्यस्तभराणां शरणागतिम् अनुष्ठितवतां, न्यस्तः भरः यैः ते न्यस्तभराः इति अर्थः। नः अस्माकं विदिताशेषवेद्यस्य सर्वज्ञस्य तव सविधे विज्ञापनविडम्बनामेताम्, एतत् विज्ञापनरूपम् अनुचितकृत्यम् त्वं क्षन्तुमर्हसि, भवान् सोढुम् अर्हसि। अस्माकम् एतं दोषं त्वं सहस्वकृपया इति ते वदन्ति। तात्पर्यमस्ति सर्वविधः भवतः सविधे एव एवं विधम् अस्मदागमनकारणं यत् वयं निवेदयामः भवच्छरणागतानाम् अस्माकं तदनुचितकृत्यं क्षाम्यतु इति वयं प्रार्थयामहे इति देवाः वदन्ति। अस्मिन् श्लोके पदानां विवरणं पश्यामः। न्यस्तभराणां, भरः इति पदमपि अस्ति, भारः इति पदमपि अस्ति। अत्र तु भरः इति। न्यस्तः भरः यैः ते न्यस्तभराः तेषाम्। अहं मम इति मनुष्यस्य लोके कर्तृत्वभारः भवति, अनन्तरं ममत्व इति भारः भवति किल, एते मदीयाः, एतेषां रक्षणं मम कर्तव्यम् इति। तादृशं यत् यः भारः अस्ति, दायित्वानि सन्ति, तत्सर्वं भगवतः चरणयोः यः निक्षिपति, तन्नाम करोति, किन्तु अहं करोमि, एते मदीयाः, मया एते रक्ष्यन्ते इति भावनया न करोति। एते भगवतः, एते अहं तु केवलं दासः इति भावेन
यद् भवति यद् भाव्यं तद् भवतु इति भावेन यः जीवति सः एव न्यस्तभरः। तादृशस्य भावना कीदृशी स्यात् इति वयम् अवगच्छामः एव। तादृशाः एव न्यस्तभराः। विदिताशेषवेद्यस्य वेत्तुं योग्यं वेद्यम् अशेषं च तत् वेद्यं च अशेषवेद्यं विदितम् अशेषवेद्यं येन सह अशेषतया यद् ज्ञातुम् योग्यं सर्वमस्ति तद् विदितं येन सः विदिताशेषवेद्यः तस्य विज्ञापनविडम्बनां विशेषेण ज्ञापनं विज्ञापनं विज्ञापनस्य विडम्बना विज्ञापनविडम्बना विडम्बनम् इति बहवः अर्थाः सन्ति। अत्र एतेषां कथनं वा एतेषां यद् आङ्ग्लभाषायां रिडिकुलस् इति वदामः किल, सः अर्थः अपि अत्र भवितुमर्हति। हास्यास्पदम् अस्ति किल अस्माकम् एवं विज्ञापनं, भगवान् न जानाति वा सर्वं, तथापि वयं भगवतः पुरतः गत्वा सर्वं निवेदयामः, मम एतद् कष्टमस्ति मम तत् कष्टमस्ति इति। कष्टस्य उत्पत्तेः पूर्वमेव भगवान् तद् जानाति, किन्तु वयं तथापि गत्वा निवेदयामः। तदेव अत्र विडम्बनम् इति कथ्यते। हास्यास्पदम् अनुचितम् इति नेगेटिव् अर्थे भवितुमर्हति। दम् क्षेपे आक्षिपामः, यत् दम्बयति आक्षिपति इति अर्थः। क्षन्तुम् इति पदे तुमुन्नान्त प्रत्ययः क्षं सहने अर्हसि अर्ह पूजायां परस्मैपदी लट्लकारः मध्यमपुरुषः एकवचनम्। एकवारं श्लोकं पठामः। त्वयि नः त्वमेतां क्षन्तुमर्हसि विदिता शेषवेद्यस्य विज्ञापनविडम्बनाम्। अग्रिमं श्लोकं प्रति गच्छामः। षडशीतितमः श्लोकः। एवं यदा देवाः कथयन्तः आसन् तदा एव भूदेवी तत्र भगवन्तं नतवती वन्दते स्म। एवं कथयति सती देवगणे तदा पृथिवी ववन्दे इति श्लोकः। इत्थं वदति देवानाम् इत्थं वदति देवानां समाजे वेधसा सह समाजे वेधसा सह ववन्दे पृथिवी देवं ववन्दे पृथिवी देवं विनतत्राणदीक्षितम् विनतत्राणदीक्षितम्। इत्थं वदति देवानां समाजे वेधसा सह ववन्दे पृथिवी देवं विनतत्राणदीक्षितम्। इत्थं वदति देवानां समाजे वेधसा सह ववन्दे पृथिवी देवं विनतत्राणदीक्षितम्। ववन्दे लिट् लकारे अस्ति वन्दते इत्यस्य। का ववन्दे? पृथिवी। पृथिवी कं ववन्दे? देवं ववन्दे। कीदृशं देवं? विनतत्राणदीक्षितं। नतानां रक्षणे दीक्षितः स्वीकृतव्रतः अस्ति सः भगवान्। सा कदा ववन्दे? अत्र सत्सप्तमी प्रयोगः अस्ति। समाजे इत्थं वदति सति। अनेन प्रकारेण समाजे वदति सति सा ववन्दे। केषां समाजः? देवानां। समाजः नाम समूहः इति अर्थः।
केन सह वर्तमानानां देवानां वेधसा सह स्थितानां देवानां कथं वदति सति अत्र इत्थम् इति पदस्य प्रकारं सूचयति एतत् पदं क्रियाविशेषणम् इति वक्तुं शक्नुमः अतः कथम् इति पदम् इत्थं देवानां समाजे वेधसा सह इत्थं वदति सति प्रथमा विभक्त्यां यद् पदमस्ति तस्य सत्सप्तमी देवानां समाजः वदति वदन् अस्ति देवानां समाजः भगवतः पुरतः वदन् अस्ति वदन् इति शत्रुप्रत्ययस्य सप्तमी रूपं किं वदति देवानां समाजे वदति सति वेधसा सह विद्यमानानां देवानां समाजे इत्थं वदति सति अनेन प्रकारेण कथयति सति विनतत्राणदीक्षितं देवं पृथिवी भवन्ते प्रतिपदार्थः देवानां समाजे सुराणां गणे सुरवृन्दे वेधसा सह ब्रह्मदेवेन सह इत्थं वदति सति पूर्वोक्तप्रकारेण कथयति सति पूर्वं यानि यानि वचनानि उक्तानि तत् सर्वमपि अत्र स्मर्तव्यम् इत्थम् इति पदेन यदि एते कण्टकाः निष्कासिताः तर्हि शिखण्डकरूपेण सुमः भवति इत्यादीनि यानि यानि वचनानि उक्तानि तानि सर्वाणि विनतत्राणदीक्षितं श्रितजनपरिपालने कृतव्रतं भगवन्तं देवं पुरुषोत्तमं पृथिवी ववन्दे भूमिः नमस्कृतवती तात्पर्यमस्ति ब्रह्मणा सह उपस्थिते देववृन्दे एवं कथयति सति भूमिः आश्रितरक्षणव्रतं भगवन्तम् अवन्दत तद्धितान्तं पदं भवति संवीयते अत्र इति समाजः संघः संसत् सभासदः इति अन्यपदानि वेधसा सकारान्तः पुल्लिङ्गः वेधस्य शब्दः तृतीया विभक्तिः एकवचनम् इत्थम् इदम् इति पदात् थमु इति प्रत्ययः विधीयते एषः अपि तद्धितप्रत्ययः भवति प्रकारवचने इति एतस्य अव्ययस्य विवरणं भवति मैनर मोड इत्यस्य एतस्य अर्थः वदति शत्रुप्रत्ययान्तं पदं तकारान्तः पुल्लिङ्गः वदति शब्दः सप्तमी एकवचनं विनतत्राणदीक्षितं विनतानां त्राणं नाम रक्षणं विनतत्राणं कुत्र दीक्षितः विनतत्राणे दीक्षितः विनतत्राणदीक्षितः तं ववन्दे वन्द् अभिवादनस्तुत्योः आत्मनेपदी लिट्लकारः प्रथमपुरुषः एकवचनं पृथिवी ववन्दे श्लोकं पठामः इत्थं वदति देवानां समाजे वेधसा सह ववन्दे पृथिवी देवं विनतत्राणदीक्षितम् भगवान् श्रीरामः वदति किल यः सकृदेव प्रपन्नाय तवास्मि इति याचते अभयं सर्वभूतेभ्यो ददामि एतत् व्रतं मम स्वीकृतव्रतः अस्ति सः केषाम् अभयदाने ये आश्रयन्ति तेभ्यः अभयदाने विनतानां त्राणे रक्षणे स्वीकृतव्रतः दीक्षितः इति अर्थः
देवी ववन्दे इति पूर्वं दृष्टवन्तः, तस्य एव अनुवर्तनम् अत्र भवति। तनुमध्या विशालाक्षी तनुमध्या विशालाक्षी तन्वी पीनपयोधरा तन्वी पीनपयोधरा मायेव महती तस्य मायेव महती तस्य वनिता रत्नरूपिणी। वनिता रत्नरूपिणी। तनुमध्या विशालाक्षी तन्वी पीनपयोधरा माया इव महती तस्य वनिता रत्नरूपिणी इति पदच्छेदः। सा ववन्दे इति पूर्वतनश्लोकेन सम्बन्धः अत्र स्मर्तव्यः। कीदृशी सा ववन्दे? एतदपि ततः वयं अध्याहारं कुर्मः। एतस्यापि स्थिता सा। कीदृशी सा? तन्वी, पुनः कीदृशी? तनुमध्या विशालाक्षी पीनपयोधरा वनितारत्नरूपिणी। कथमिव स्थिता? महती माया इव। कथमिव सा अस्ति इति अत्र स्थिता इति पदं वयम् एतस्य अध्याहारं कुर्मः। कस्य माया? तस्य भगवतः। तन्वी तनुमध्या विशालाक्षी पीनपयोधरा वनितारत्नरूपिणी तस्य महती माया इव स्थिता तत्र स्थिता ववन्ते। प्रतिपदार्थं पश्यामः। तन्वी कृशांगी, तनुमध्या मध्यभागे ततोपि तनीयसि, तन्नाम कटिभागः। उदरम् अत्यन्तं कृशं भवति। विशालाक्षी दीर्घनयना, पीनपयोधरा तीव्रस्तनी, वनिता रत्नरूपिणी। रत्न इति पदम् अत्र उत्तमत्वं सूचयति। जातिषु यद्यद् श्रेष्ठं तद् रत्न संज्ञया अभिधीयते इति कथनमस्ति। पुत्ररत्नम् इत्युक्ते श्रेष्ठः पुत्रः इति अर्थः। ग्रन्थरत्नम् इत्युक्ते उत्तमः ग्रन्थः इति अर्थः। तथा वनितारत्नम् इत्युक्ते उत्तमा वनिता, उत्तमा स्त्री, उत्तमवनितायाः शरीरम् आस्थिता इति अर्थः। उत्तमस्त्रियाः शरीरम् आस्थाय भूमि तत्र स्थितवती। अन्यत्र एकवारं यदा पृथुमहाराजः प्रार्थयते यज्ञम् अनुष्ठाय, ततः परं पृथिव्याः सकाशात् धनानि ऐश्वर्यं प्रार्थयते, तदा देवी धेनुरूपेण तत्र शरीरम् आस्थाय प्रकटिता भवति। भागवतकथायां वयं पश्यामः। अत्र उत्तमवनिता शरीरम् आस्थाय स्थिता इति अर्थः। तस्य महती माया इव, विष्णोः भगवतः मूर्ता महामाया शक्तिः इव। माया शक्तिः एव मूर्तरूपम् आसाद्य स्थिता चेत् कथं स्यात्? तथा तादृशी तत्र स्थिता ववन्दे। अस्यापि तात्पर्यं सरलमेव। कृशांगी तनूदरयुक्ता, तनु उदरं, कृशोदरा, दीर्घनयना, पीवरस्तनी, नारीषु उत्तमा सा भूमिः,
भगवतः मायाशक्तेः मूर्तरूपा इव स्थिता तम् अवन्दत। अत्र पदविवरणे पश्यामः तन्वी इति पदं। तनुः इति पदस्य सामान्यतया भ्रमः भवति। तनुः इति पदस्य कः अर्थः, किं लिङ्गम्, अनयोः विषये प्रायः भ्रमः भवति। अत्र विशेषणपदं तन्वी तनुः इति। किन्तु तनुः इति नामपदमपि अस्ति, तत् स्त्रीलिङ्गे भवति, शरीरम् इति अर्थः। तनुः तनू इति। अत्र अस्मिन् सन्दर्भे तनुः तन्वी तनु इति विशेषणपदानि कृशत्वं सूचयन्ति, कृशार्थे उपयुज्यते। अल्प कृश इति अर्थः। तनुमध्या, तनु मध्यं यस्याः सा, अथवा तनुः मध्यभागः यस्याः सा। विशालाक्षी, विशाले अक्षिणी यस्याः सा, विशालाक्षी। अक्षिशब्दः इकारान्त नपुंसकलिंग अक्षिशब्दः, किन्तु समासान्ते अकारान्तं रूपं प्राप्नोति पुल्लिङ्गे, पुण्डरीकाक्षः इति। स्त्रीलिङ्गे तदेव ई प्रत्ययं प्राप्य विशालाक्षी मीनाक्षी इति रूपं प्राप्नोति। पीनपयोधरा, पीन नाम स्थूल, पीवर, पीनौ पयोधरौ यस्याः सा, पीनपयोधरा। पयोधरपदस्य अपि अत्र वक्तव्यं। पयांसि धार्यन्ते इति अनेन इति पयोधरः। वनितारत्नरूपिणी, वनितासु रत्नं, वनितारत्नं तन्नाम श्रेष्ठम् इति अर्थः। वनितारत्नस्य रूपं वनितारत्नरूपं, वनितारत्नरूपम् अस्याः अस्ति इति वनितारत्नरूपिणी कथितान्तपदम्। सरलाः एव त्रयः अपि अद्यतनश्लोकाः। 87तमं श्लोकं सकृत् पठामः। तनुमध्या विशालाक्षी तन्वी पीनपयोधरा मायेव महती तस्य वनितारत्नरूपिणी। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः।